तत्त्वे सदा लीनो रामकृष्ण समाज्ञया यो धर्मस्थापनरतो वीरेशं तं नमाम्यहम् वीरेशं तं नमाम्यहम्। मुनित्रयं नमस्कृत्य तदुक्ति परिभावित व्याकरण सिद्धांत कौमुदीयं रच्यते। आपत्तिस्य च तद्धिते नास्ति इति सूत्रे प्राग्दीव्यतीये किं गर्गेभ्यः हितं गर्गीयम् इति तत्र बहुवचनान्तेन विग्रहे तत्र गार्ग्यशब्दात् छप् प्रत्ययो भवति। तदा तस्य छप् प्रत्ययस्य प्राग्दीव्यतीयत्वाभावात् तस्मिन् छप् प्रत्यये परे यञयोश्च इति अवश्यं यञः लुग् भवत्येव। आपत्यस्य च इति नाम तत्र गोत्रे लुगचि इति सूत्रेण लुग् न भवति, अपि तु लुग् भवति इति कारणेन गर्ग इति जायते। गर्ग इति अस्ति चेत् आदिवृद्धिः न भवति, लुग् भवत्येव इति कृत्वा आदिवृद्धिः नास्ति, न आदिवृद्धिः। अतः गर्ग ईय इस्य यकार लोपे गर्गीयम् इति रूपम् इत्यर्थः। इदानीम् अचि किम्? अचि परे इति उक्तम्। गोत्रे लुगचि अचि परे गर्गेभ्यः आगतं तथा आगतः इति अर्थे हेतु मनुष्येभ्योऽन्यतरस्यां रूप्यः इति सूत्रेण रूप्यप्रत्यये गर्गरूप्यमिति भवति। अत्र गर्गेभ्यः आगतं गार्ग्ये शब्दात् रूप्यप्रत्यये यञश्च इति लुकि गर्गरूप्यमित्येव भवति। यदि अजादौ इति न वदामः, अजादौ प्राग्दिव्यतीये विवक्षिते इति न वदामः, तत्र रूप्यप्रत्ययः यद्यपि प्राग्दिव्यतीयो वर्तते, पुनः गार्ग्ये इत्यत्र गोत्रप्रत्ययः यञ् अस्ति, तस्य अलुक् स्यात्। अजादौ इति न वदामश्चेत् तस्य अलुकि गर्गरूप्यमिति न भवेत्, गार्ग्यरूपमिति अनिष्टं। गार्ग्यशब्दात् पुनः छप् प्रत्ययः भवेत्, पुनः अनिष्टमेव। अतः गर्गेभ्यः आगतम् इत्यर्थे गर्गरूप्यमित्येव भवति। अजादि प्रत्ययत्वाभावात् अत्र गोत्रे लुगचि इति सूत्रेण अलुक् न भवति, अपि तु यञयोश्च इति सूत्रेण लुगेव भवति इति तात्पर्यम्। गर्गरूप्यमिति अस्य बालमनोरमायां किञ्चित् व्याख्यानमस्ति। हेतुमनुष्येभ्यो अन्यतरस्यां रूप्यः इति रूप्यप्रत्ययः, अतः
तत्र गर्गेभ्यः आगतम् इत्यर्थे गार्ग्यशब्दात् रूप्यप्रत्ययः तस्य प्राग्दिव्यतीयत्वेपि अजादित्वाभावात् तस्मिन् परे यञः अलुक् न नाम गोत्रे लुगचि इति सूत्रेण अजादित्वाभावात् अलुक् न भवति अपि तु यञोश्च इति लुगेव भवति लुक् भवति चेत् तत्र गर्गरूप्यम् इति सिद्ध्यति अजादौ प्राग्दिव्यतीये विवक्षिते इति उक्तमस्ति अजादौ प्राग्दिव्यतीये विवक्षिते विवक्षिते इति विषयसप्तमी किमर्थम् परसप्तमी स्वीक्रियताम् इति चेत् उच्यते यदि तु अजादौ प्राग्दिव्यतीये प्रत्यये परे इति व्याख्यायेत यदि तु अजादौ प्राग्दिव्यतीये प्रत्यये परे इति व्याख्यायेत तर्हि गार्ग्यशब्दात् छे परे गार्ग्यशब्दात् छे परे इदानीं छकारस्य इ आदेशे कृते अलुग् विधिः प्रवर्तेत नाम अलुक् यतोहि गार्ग्य इत्यस्मात् इदानीम् इ आदेशे अजादिप्रत्ययः अस्ति अग्रे प्राग्दिव्यतीयः अतः गोत्रप्रत्ययस्य अलुक् स्यात् अलुक् भवति चेत् पुनः गार्ग्य ईय पुनः गार्गीय गार्ग्य गार्ग्य रूप्यमिति स्यात् छप्रत्यये अस्मिन् विषये उच्यते छप्रत्यये इ आदेशे कृते अलुग् विधिः प्रवर्तेत न तु ततः प्राक् नाम छप्रत्ययात् प्राक् अलुग् विधिः न प्रवर्तेत यतोहि अजादिप्रत्ययः कदा भवति यदा छप्रत्ययः क्रियते इ आदेशः क्रियते तदा एव अजादिप्रत्ययपरकत्वं भवति तस्मात् पूर्वम् अजादिप्रत्ययपरकत्वं नास्ति छप्रत्ययात् पूर्वम् अजादिपरकत्वं नास्ति अतः इदानीं यदा गार्ग्यशब्दात् छप्रत्ययः क्रियते इ आदेशः क्रियते तदा एव तत्र अलुग्विधिः प्रवर्तते यतोहि अजादौ प्राग्दिव्यतीये परे इति अर्थः यावत्पर्यन्तम् अग्रे इ आदेशो न भवति तावत्पर्यन्तम् अलुग्विधिः न प्रवर्तते अतः परे इति कथनेन तावत्पर्यन्तं प्रतीक्षा करणीया विवक्षिते इत्युक्ते चिकीर्षिते कर्तुम् इच्छामः इदानीं न कुर्मः इदानीं न क्रियते चेदपि तत् प्रवर्तते अतः एवञ्च छप्रवृत्तेः प्राक् एवमपि अस्ति इदानीं गार्ग्यरूप्य छप्रवृत्तेः प्राक् छप्रत्ययस्य प्रवृत्तेः पूर्वं यञोश्च इति यञः लुकि कृते नाम गर्गेभ्यः आगतम् इत्यर्थे गार्ग्य शब्दात् छप्रत्ययः यदि इष्यते तर्हि छप्रवृत्तेः प्राक् यञोश्च इति यञः लुकि कृते यञोश्च इति तत्र यञ् प्रत्ययस्य लुक् भवति बहुत्वे तर्हि गर्ग इत्येव भवति गर्ग इति भवति चेत् आदिवृद्धेः निवृत्तौ नाम गार्ग्य इति आसीत् खलु पूर्वम् इदानीं यञः लुक् भवति चेत् यञ् प्रत्ययं निमित्तीकृत्य या आदिवृद्धिः सापि निवर्तते निमित्तस्य अपाये नैमित्तिकस्यापि अपायः इति काचित् परिभाषा अस्ति अतः यञ् प्रत्ययस्य लुक् भवति चेत् यञ् प्रत्ययं निमित्तीकृत्य जाता या आदिवृद्धिः सापि निवर्तते तर्हि इदानीं गर्गशब्दः अवशिष्टो भवति तस्य वृद्धत्वाभावात् ततः छप्रत्ययो न भवति अपि तु तस्येदमिति अणि सति गर्गाः छात्राः इत्येव स्यात् नो चेत्
तत्र वृद्धत्वाभावात् यतोहि लुकि सति गर्ग इत्येव भवति। गर्ग इति भवति चेत् वृद्धसंज्ञा भवति न भवति, वृद्धत्वाभावात् छप् प्रत्ययोऽपि न भवति। अतः तत्र गर्गाः छात्राः इत्येव स्यात्, गार्गीयाः इति रूपं न स्यात्। अतः किमुच्यते, अजादौ प्रत्यये विवक्षिते, अजादौ प्रत्यये चिकीर्षिते इति व्याख्याने तु अ, गर्गेभ्यः आगतम् अथवा गर्गाणां छात्राः इत्यर्थे चप्रत्यये विवक्षिते, चप्रत्ययं कर्तुम् इच्छामः, तदा चप्रत्ययस्य प्रवृत्तेः पूर्वमेव प्रागेव यनि, यनि कृते अलुग्विधेः प्रवृत्तौ इदानीं चप्रत्ययं करिष्यामः। अतः अजादिप्रत्ययः विवक्ष्यते, अजादिप्रत्ययः चिकीर्ष्यते अग्रे इति कारणेन इदानीमेव तत्र गोत्रप्रत्ययस्य अलुग्विधेः नाम यञः अलुग् भवति चेत् यञन्तस्य वृद्धत्वात्, यञ् अस्ति चेत् गार्ग्य इति भवति। गार्ग्य इति भवति चेत् वृद्धसंज्ञा अस्ति, वृद्धत्वात् तत्र छप् प्रत्ययः अवश्यं प्रवर्तते एव। अतः इदानीं किं जातं, गार्ग्य ईय इति जातं, लुक् नास्ति, यजनोश्चय सूत्रेण अत्र लुक् नास्ति, अलुक् इति उक्तं, गोत्रप्रत्ययस्य लुक् नास्ति। तर्हि गार्ग्य छ, गार्ग्य ईय, गार्ग्यो ईय, अनन्तरं यकारलोपे गार्गीय इति एवं रूपेण रूपं सिद्ध्यति इष्टम् इत्यर्थः। अतः अजादौ प्राग्दिव्यतीये विवक्षिते नाम चिकीर्षिते इत्यस्य प्रयोजनमुक्तम्। अजादौ प्राग्दिव्यतीये प्रत्यये परे इति चेत् गार्गीयाः इति रूपं न भवति, लुक् भवति तत्र, तदा तु गर्गाः इत्येव स्यात्। यदि अजादौ प्राग्दिव्यतीये विवक्षिते इति चिकीर्षिते इति तत्र विषयसप्तमीं वदामः, तदा तावत् इदानीं छप्रत्ययः न प्रवृत्तः चेदपि अग्रे छप्रत्ययः प्रवर्तिष्यते, भविष्यति। अतः भविष्यत्कालिक छप्रत्ययमादाय अजादौ विवक्षिते इति उक्त्वा इदानीमेव गोत्रप्रत्ययस्य अलुक् उच्यते। गोत्रप्रत्ययस्य लुक् नास्ति चेत् गार्ग्य इति वृद्धसंज्ञा भवति, वृद्धसंज्ञा भवति चेत् छप्रत्ययो भवति। अतः गार्ग्य छ, गार्ग्य ईय, आकारलोपे यकारलोपे गार्गीय इति रूपं सिद्ध्यति इति अस्य आशयः। अतः अजादौ प्राग्दिव्यतिः विवक्षिते इति तत्र विषयसप्तमी एव स्वीकरणीया इति अस्य व्याख्यानस्य आशयः। अनन्तरं यलोपविधौ आपत्त्यस्येति किम्, यलोपविधौ नाम आपत्यस्य च तद्धितेनाति इति सूत्रे आपत्यस्य इति किमर्थम्, यलोपविधौ आपत्यस्य इति किमर्थम् इति चेत् सङ्काशेन निर्वृत्तं नगरं साङ्काश्यम्, सङ्काशादिभ्योऽन्यः इति सूत्रेण सङ्काशेन निर्वृत्तं निर्मितं नगरम् इति सङ्काशशब्दात् निर्वृत्तम् इत्यर्थे, सङ्काशेन निर्वृत्तम् इत्यर्थे ण्यप्रत्ययो भवति। अतः सङ्काशण्य, सङ्काशय, साङ्काश्य इति जातं, साङ्काश्य। इदानीं ततः, ततः इत्युक्ते साङ्काश्ये भवम्, साङ्काश्ये भवः इत्यर्थे धन्वयोपधाद् वुञ् इति तत्र वुञ् प्रत्यये, यकारोपधशब्दात् वुञ् प्रत्यये भवार्थे साङ्काश्य, साङ्काश्य वुञ् अकादेशे साङ्काश्य अक, यस्येति चेति अकारलोपे साङ्काश्यक इति रूपं भवति। अत्र यः यकारः अस्ति साङ्काश्य इत्यस्मात् वुञ् प्रत्ययः कृतः, अकादेशे अजादिः अस्ति, अतः अजादौ प्राग्दिव्यतीये विवक्षिते तत्र नाम तद्धिते परे इत्यर्थः, तद्धिते परे, प्राग्दिव्यतीये इति नास्ति, तद्धिते परे, तद्धिते परे हलः परस्य अपत्ययकारस्य इति उक्तम्।
आपत्यस्य च इति नास्ति चेत् हलः परस्य यकारस्य लोपो भवति इति सूत्रार्थः। हलः परस्य यकारस्य इदानीं साङ्काश्य इत्यत्र साङ्काश शकारादग्रे यकारो वर्तते, तस्य हलः परस्य यकारस्य लोपः स्यात्। लोपः भवति चेत् साङ्काश्यकः इति रूपं न भवति। अतः किमुक्तम्, आपत्यस्य इति उक्तं। नाम अपत्यसम्बन्धसकारः यकारः एव भवेत्। अत्र यः यकारः अस्ति सः तेन निर्वृत्तम् इत्यर्थे सङ्काशशब्दात् ण्यप्रत्ययः कृतः। अतः अत्र साङ्काश्य इत्यत्र यः यकारः अस्ति सः यकारः अपत्यसम्बद्धः यकारः नास्ति। अपत्येन सम्बद्धः यकारः नास्ति, अपि तु तत्र भवार्थे विद्यमानः यकारः, निर्वृत्तार्थे विद्यमानः यकारः, तेन निर्वृत्तम् इत्यर्थे सङ्काशादिभ्यो ण्यः इति निर्वृत्तार्थे विद्यमानः यकारः। अतः आपत्यस्य च इति कथनात् अत्र यकारस्य लोपो न भवति, अपि तु साङ्काशिकः इत्येव रूपमित्यर्थः। तद्धिते किम् तद्धिते किम् तद्धिते परे इति उक्तं खलु, तत् किमर्थम् इति चेत् गार्ग्ये गार्ग्ययोः, गार्ग्ये इति सप्तम् एकवचनं, गार्ग्य इति अस्ति। अत्रापि अजादिप्रत्ययः अस्ति। नाम तद् अत्र गार्ग्य इ प्रत्ययः वर्तते। यदि तद्धिते इति नोच्यते तर्हि कस्मिंश्चित् प्रत्यये परे तत्र यकारस्य लोपः स्यात्, अलः परस्य यकारस्य लोपः स्यात्। अतः किमुक्तं, गार्ग्य इत्यत्र तद्धित इति कथनात् अत्र यः इ प्रत्ययः अस्ति, गार्ग्य इ सप्तमी विभक्तिप्रत्ययः, स तु तद्धितः नास्ति। अतः तद्धिते परे इति कथनात् अत्र तद्धितप्रत्ययः नास्ति इति कारणेन अत्र यकारलोपो न भवति, अपि तु गार्ग्य इ गुणे गार्ग्ये, एवमेव गार्ग्ययोः, गार्ग्य ओस्, अत्रापि अजादि प्रत्ययः वर्तते। तद्धितः इति यदि न स्यात् तदा अत्र पूर्वस्य यकारस्य लोपः स्यात्, गार्ग्ययोः इति रूपं न स्यात्। अनाति इति किम्, आपत्यस्य च तद्धिते अनाति, तद्धिते नाति इति सूत्रं वर्तते। अत्र अनाति इति न वदामश्चेत् यः हलः परस्य अपत्ययकारो वर्तते, हलः परः अपत्ययकारो वर्तते, तस्य यकारस्य लोपः स्यात्। अनाति इति कथयामश्चेत् एवमेव यकारलोपः स्यात्। यकारलोपे तत्र गार्ग्यायणः इति उक्तम्। अनाति इति किं, गार्ग्यायणः, गर्गस्य युवापत्यं, गर्गस्य गोत्रापत्यं गार्ग्यः, तस्य अपत्यं गार्ग्यायणः इति तात्पर्यम्। गार्ग्यायणः इत्यत्र गार्ग्य आयन इति अस्ति। गार्ग्य आयन, गार्ग्य आयन इत्यत्र अग्रे आयन इति, आयनेयनीयः इति तत्र अकारस्य आयनादेशे गार्ग्य आयन इति आकारः अग्रे वर्तते। अतः अनेन सूत्रेण गार्ग्य इति यकारस्य लोपो न भवति, अपि तु यस्य चेत् यकारलोपे गार्ग्यायणः इति सिद्धं लभ्यते। एवञ्च अनाति इति कथनेन गार्ग्यायणः इत्यत्र यकारलोपो न भवति इति तात्पर्यम्। एतावता तत्र बालमनोरमायाम् उक्तम्। अनन्तरं यूनिलुप् इति प्राग्दीव्यतीयः इत्यनुवृत्तेः प्रत्ययाधिकाराच्च प्राग्दीव्यतीये प्रत्यये इति लभ्यते। तत्र योनिलुक् इति सूत्रे
प्राग्दिव्यतीयः इति अधिकारः अस्ति एव। प्रत्ययाधिकारोऽपि वर्तते, प्रत्ययः परश्च। प्राग्दिव्यतीये प्रत्यये इति, यतोहि प्राग्दिव्यतोनिति प्राग्दिव्यतीयम् अनुवर्तते। अतः प्राग्दिव्यतीये परे इत्युक्ते प्राग्दिव्यतीये प्रत्यये परे इत्यर्थः। अतः अत्रापि अचीति प्रत्ययविशेषणं अतः तदादिविधिः। विषयसप्तम्येषा न तु परसप्तमी इत्याह। अत्र विषयसप्तमी एव स्वीकरणीया, न तु परसप्तमी इति। तत्र अनुवृत्तिविषये किञ्चित् उक्तम्। अनन्तरं तदाह अजादौ देवदत् अजादौ प्राग्दिव्यतीये विवक्षिते इति। नाम अत्र यूनिलुक् इति सूत्रे अजादौ प्राग्दिव्यतीये प्रत्यये विवक्षिते इति वर्तते। तस्मिन् विषये इदानीम् अग्रे विचारः क्रियते। यूनिलुक् इति सूत्रं द्विपदमिदं सूत्रं। वस्तुतः अत्र गोत्रमिति पदम् आगतं। युवा यूनि इति तत्र पदम् आगतं। वस्तुतः गोत्रम् इति नाम, गोत्रं नाम किम् इति वयम् इदानीं न जानीमः। एवमेव युवापत्यं नाम किम् इत्यपि वयं सद्यः न जानीमः, परन्तु अग्रे आगमिष्यति। परन्तु सन्दर्भवशात् एतत् सूत्रम् आदाय उक्तं। योनिलुक् नाम युवप्रत्ययस्य लुक् इत्यर्थः। युवप्रत्यये लुक् स्यात्। अत्रापि युवप्रत्यये परे इति नास्ति। अजादौ प्राग्दिव्यतीये विवक्षिते, पूर्वसूत्रात् सर्वमनुवर्तते। अजादौ प्राग्दिव्यतीये प्रत्यये विवक्षिते युवप्रत्ययस्य लुक् स्यात्। यूनि इत्युक्ते युवार्थे विद्यमानस्य प्रत्ययस्य लुक् स्यात् इति। उदाहरणं ग्लुचुकस्य गोत्रापत्यं ग्लुचुकायनिः। अजादौ प्राग्दिव्यतीये प्रत्यये विवक्षिते युवप्रत्ययस्य लुक् स्यात् इति सर्वैः ज्ञायते इति चिन्तयामि। ग्लुचु ग्लुचुकस्य गोत्रापत्यं ग्लुचुकायनिः। ग्लुचुकस्य, ग्लुचुकः इति कश्चित् महर्षिः, तस्य गोत्रापत्यम् इति नाम तृतीयापत्यम्। अपत्यं पौत्रप्रभृतिगोत्रमिति उक्तम्। अतः तृतीयापत्यमारभ्य गोत्रसंज्ञा विधीयते। अतः तत्र गुरुचुकस्य गोत्रापत्यम् इत्यर्थे गुरुचुकायनिः इति रूपं भवति। तत् कथं भवति इति चेत्, गुरुचुकायन शब्दात् फिन् प्रत्ययः। फिन् केन सूत्रेण? फिन् प्रत्ययः इत्युक्ते राचाम् अवृद्धात् फिन् बहुलम्। राचाम् अवृद्धात् फिन् बहुलम् इति तत्र फिन् प्रत्ययः। गुरुचुकस्य गोत्रापत्यं गुरुचुकायनिः। ग्लुचुकस्य गोत्रापत्यं नाम तृतीयापत्यम् इत्यर्थः। ग्लुचुक शब्दात् ग्लुचुक इति शब्दात् फिन् प्रत्ययः। फिन् नाम प्राचामवृद्धात् फिन् बहुलम् इति सूत्रेण फिन् प्रत्ययो भवति। फिन् भवति चेत् तत्र फकारस्य आदेशो भवति, इकारः तथैव तिष्ठति, नकारस्य लोपो भवति। अतः आयनी इति सिद्धम्। आयनी, ग्लुचुक आयनी, ग्लुचुक आयनी, ग्लुचुकायनी। अत्रापि यस्य इति आकारलोपे ग्लुचुक आयनि, ग्लुचुकायनि इति जायते। अत्र आदिवृद्धिः नास्ति। किमर्थं नास्ति इत्युक्ते फिन् प्रत्ययः। फिन् इत्यत्र नकारः इत्यस्ति। अतः अत्र आदिवृद्धिः न भवति इति वक्तुम्। अतः ग्लुचुकस्य गोत्रापत्यं ग्लुचुकायनिः। ततः युवापत्ये फिन् भवति। फिन् नाम ग्लुचुकशब्दात् युवप्रत्यये ग्लुचुक अण्
युवार्थे तत्र तस्यापत्यम् इत्यनेनैव यण् भवति। यण् भवति चेत् न न अण् अण् युवापत्ये तस्यापत्यमिति अण् भवति चेत् ग्लुचुकायनि अण्, ग्लुचुकायनि अण् इति आसीत्, ग्लुचुकायनि अ। इदानीं तत्र आदिवृद्धौ अण् भवति चेत् आदिवृद्धिर्भवति, अतः ग्लौचुकायन, ग्लौचुकायनि इत्यस्मात् इदानीम् अण् प्रत्ययः अस्ति। ग्लौचुकायनि अ इत्यत्र इदानीम् अकारस्य लोपे ग्लौचुकायनः इति रूपं सिद्ध्यति। नाम ग्लुचुकस्य गोत्रापत्यं ग्लुचुकायनिः, ग्लुचुकस्य युवापत्यं ग्लौचुकायनः। एवं रूपेण भेदः अस्ति, अतः भेदः ज्ञातव्यः। यतो हि लुचुकस्य गोत्रापत्यम् इति तृतीयापत्ये तत्र फिन् प्राचामूर्धात् फिन् बहुलमिति फिन् प्रत्ययः भवति। तत्र आयनादेशे आयनि इति जातम्। आदिवृद्धिस्तु नास्ति, यतोहि तद्धिते शुचामादेः इति च इति न प्रवर्तते। कित्वाभावात् ङित्वाभावात् णित्वाभावात्, अतः लुचुकस्य गोत्रापत्यं पुमान् ग्लुचुकायनिः इति भवति, न तु ग्लौचुकायनिः। अतः गुलुचुकस्य गोत्रापत्यं गुलुचुकायिनिः इति रूपं भवति। अनन्तरं वक्ष्यमाणः पिन्, पश्यन्तु, वस्तुतः अत्र युवसंज्ञा वा भवतु गोत्रसंज्ञा वा भवतु अग्रे एव वर्तते, परन्तु इदानीमेव तत् सन्दर्भवशात् कार्यमुक्तम्, अतः वक्ष्यमाणः पिन् इत्येव लिख्यते। अग्रे वक्ष्यते सः पिन् भवति इति। अनन्तरं ततः यूनि अण् इति लिखितं। ततः यून्यण्, ततः इत्युक्ते ततः इति कुतः? ग्लुचुकायनि शब्दात् इत्यर्थः। ग्लुचुकायनि नाम ग्लुचुकायनेः इमे पदार्थाः अयम् इत्यर्थे ग्लौचुकायन इति रूपं भवति। ग्लौचुकायन कथं? ग्लुचुकस्य गोत्रापत्यं ग्लुचुकायनिः, ग्लुचुकायनेः युवापत्यम् इत्यर्थे इदानीं तत्र अग्रे अण् प्रत्ययो भवति। अण् प्रत्ययः भवति चेत् नाम ग्लुचुकायनि अण् इति अस्ति। युवापत्ये तस्यापत्यं सूत्रेण एव अण् प्रत्ययः। ग्लुचुकायनि अण् इति अस्ति चेत् इदानीं तत्र अण् णित् भवति, अतः आदिवृद्धौ ग्लौचुकायनः इति भवति। ग्लुचुकायनेः अपत्यम्, नाम युवापत्यमित्यर्थः, चतुर्थापत्यमित्यर्थः। अतः ग्लौचुकायनः इति रूपं भवति। ग्लौचुकायनस्य छात्रः सोऽपि ग्लौचुकायनः एव भवति। अणः लुकि वृद्धत्वाभावात् छोन इति लिखितं, तद् वदामि। इदानीं कोऽपि प्रश्नः? See, this हम्म, gluchika, हम्म, gluchikasya गोत्रापत्यम् हाँ, अथ अथ इञ् इति इञ् न भवति इति न इञ् न भवति। तत्र अग्रे विशिष्टं सूत्रमस्ति, प्राचामवृद्धात् फिन् बहुलम् इति। अतः फिन् प्रत्ययः भवति विशिष्टविहितत्वात्। अयं विचारः अपि अत्र अस्ति अग्रे। ननु ग्लुचुकस्य गोत्रापत्यं ग्लुचुकायनिः इति कथम् अत इञ् इति इनः प्राप्तेः इति प्रश्नः अस्ति अग्रे तत्र बालमनोरमायाम्। इत्यदाह वक्ष्यमाणः पिन् नाम विशिष्टविहितत्वात् तत्र प्राचामवृद्धात् पिन् बहुलमिति सूत्रेण पिन् प्रत्ययो भवति, अत इति सूत्रं बाधित्वा। अतः अत इति न भवति, तस्य स्थाने फिन् फिन् प्रत्ययो भवति। फिन् इति तत्र न ञित् न णित् न कित्, अतः आदिवृद्धिः नास्ति, अतः ग्लुचुकायनिः इत्येव भवति। ग्लुचुकस्य गोत्रापत्यं नाम तृतीयापत्यं ग्लुचुकायनिः इति रूपं। तस्मात् पुनः यून्यपत्ये नाम ग्लुचुकस्य युवापत्यम् इत्यर्थे ग्लौचुकायनः इति रूपं। तत्र तस्यापत्यम् इति अण् प्रत्ययः।
यतोहि अन्येन किमपि तत्र नास्ति इति कृत्वा ग्लौचुकायनेः अत्र तु अत इन् इति न प्रवर्तते। इकारान्तः अस्ति ग्लुचुकायनेः युवापत्यम्। अतः नाम ग्लुचुकायनेः अपत्यं ग्लुचुकस्य युवापत्यं समानः एव अर्थः। ग्लौचुकायनेः न ग्लुचुकायनेः अपत्यं ग्लौचुकायनः ग्लुचुकस्य युवापत्यमपि ग्लौचुकायनः। अतः युवापत्यं नाम चतुर्थापत्यमिति। प्रपौत्रः पुत्रः पौत्रः प्रपौत्रः। पुत्रस्य अत्र गोत्रसंज्ञा नास्ति। पौत्रस्य पौत्रमारभ्य गोत्रसंज्ञा अस्ति। केवलं चतुर्थस्य जीवति तु वंश्ये युवा इति अग्रे वक्ष्यते। केवलं चतुर्थापत्यस्यैव युवसंज्ञा उच्यते। अतः इदानीं तत्र ग्लुचुकायनेः अपत्यम् ततः ततः इत्युक्ते ग्लुचुकायनि शब्दात् यूनि नाम युवापत्ये अर्थे अण् प्रत्ययो भवति। तस्यापत्यम् इति सूत्रेण अण् प्रत्ययो भवति। ग्लुचुकायनि अण् आदिवृद्धौ ग्लौचुकायनि अ यस्येति इकारलोपे ग्लौचुकायन ग्लौचुकायनः इति विभक्तिकार्ये रूपं भवति। महोदय एकः इदानीं प्रश्नः हा पृच्छामि वा? अवश्यम् अवश्यम्। अत्र द्युचुकः इति एव प्रातिपदिकं भवति वा? ग्लुचुकस्य इति वदन्ति वा? तदेव प्रातिपदिकं ग्लुचुकस् भवति। न ग्लुचुकस्य प्रातिपदिकं युवापत्यमिति किं अर्थः। भवेत्? प्रातिपदिकं ग्लुचुकायनि इत्येव प्रातिपदिकं। प्रातिपदिकमेव ग्लुचुकायनि वा? यदा अण् प्रत्ययं करोति युवापत्ये अर्थे तदा तु ग्लुचुकायनि इत्येव प्रातिपदिकम्। तर्हि यथा वयं प्राक् एव यथा प्रारम्भम् एव पश्यामः चेत् अपत्यं गोत्रापत्यं युवापत्यं तावदेव आगच्छति किल? यथा सत्यं। वयम् अपत्यं पश्यामः चेत् किं भवति प्रातिपदिकम्? केवलम् अपत्यं पश्यामश्चेत् ग्लुचुक इत्येव। ग्लुचुक इत्येव तत्र अपत्यार्थे अणेव भवति किल? तदनन्तरं गोत्रापत्ये फिन् पुनः युवापत्ये अण्। एवमेव। तर्हि प्रातिपदिकं भिन्नमेव भवति वा? अपत्यार्थे गोत्रापत्ये पुनः युवापत्ये। इदानीं तत्र महर्षिवाचकः शब्दः अस्ति। अतः गोत्रापत्यविचारः क्रियते। नाम ग्लुचुकस्य गोत्रापत्यमित्येव। तस्यापत्यमिति सूत्रे अनन्तरापत्यं वा गोत्रापत्यं वा इति तत्र विचारः अस्ति अग्रे। इदानीं तावत् अनन्तरापत्ये नास्ति। गोत्रापत्यमित्यर्थे तत्र फिन् प्रत्ययः प्राचामवृद्धात् फिन् बहुलमिति। अतः ग्लुचुकस्य गोत्रापत्यमित्येव। नो चेत् पुनः तत्र अतैन् इत्यस्यापि पुनः प्रवृत्तिः तत् अतैन् इत्यपि एवमेव भवति। तदेव अतैन् इत्यपि गोत्रापत्येपि भवति युवापत्य अनन्तरापत्येपि भवति। दशरथस्यापत्यं दाशरथिः इति वत्। तर्हि तदा प्रातिपदिकं किं भवेत्? तदा तु ग्लौचुकी इति स्यात्। ग्लौचुकी। अतः अतः एव प्रातिपदिकं किं भवेत् इति एव प्रश्नः। प्रातिपदिकं तु इदानीं गोत्रापत्यमिति क्रियते तदा तु ग्लुचुक इति। यतोहि तृतीयापत्यं स्वीकरणीयं। तृतीयापत्यं चेत् अनन्तरापत्यं स्वीकर्तुं न शक्यते। अतः अनन्तरापत्यं प्रातिपदिकं न भवति। तस्मात् ग्लुचुक इति मूलपुरुषः यः अस्ति तदेव प्रातिपदिकं भवति। अतः ग्लुचुकशब्दादेव गोत्रप्रत्यये अर्थे फिन् प्रत्ययो भवति। ग्लुचुकशब्दात् तत्र फिन् प्रत्ययः अनन्तरापत्ये नास्ति। पुनः युवापत्ये पुनः ग्लुचुकशब्दः एव ग्लुचुकायनि इति प्रातिपदिकं भवति किल? सत्यं। ग्लुचुकायनि इति प्रातिपदिकं। तस्मात् तस्यापत्यमिति अण् प्रत्ययः नाम अनन्तरापत्ये ग्लुचुकायनेः अपत्यम्।
नाम ग्लुचुकस्य युवापत्यम् इति तात्पर्यम्। यतोहि ग्लुचुक इति मूलपुरुषः अस्ति। अतः प्रत्ययस्तावत् कस्मात् भवति? ग्लुचुकशब्दात् साक्षात् न, साक्षात् तत्र अण् प्रत्ययः नास्ति। अण् प्रत्ययः भवति चेत् केवलं ग्लौचुकः इति स्यात्। तदेव तद् न स्वीकुर्मः किल, केवलं गुरुचुक इति एव स्वीकृतवन्तः एवं गोत्रापत्यविषये। सत्यं। पुनः नाम अर्थः कः स्वीक्रियते तदाधारेण। गोत्रापत्यम् इति स्वीक्रियते तर्हि ग्लुचुकशब्दात् तत्र किन् प्रत्ययः ग्लुचुकायनिः इति सिद्धम्। इदानीं युवापत्यं नाम ततः ग्लुचुकायनेः पुनः युवापत्यम् इति नास्ति। तत्र तु प्रत्ययपरम्परा स्यात् तर्हि। यतोहि एतावत्पर्यन्तं कति जनाः उत्पन्नाः? तर्हि पुनः सहस्रं लुचुकायनेः इति वदामः एव चेत् पुनः अपत्यमेव भवति किल। सत्यं ग्लुचुकायनेः अपत्यं, ग्लुचुकायने गोत्रापत्यं, ग्लुचुकायने युवापत्यम्, एवं पुनः अण् प्रत्ययम् इञ् प्रत्ययं भिन् प्रत्ययम् अण् प्रत्ययम् एवमेव कुर्वन्तः भवामश्चेत् एतावत्पर्यन्तं सहस्रं जनाः गतवन्तः स्युः। तर्हि सहस्रप्रत्ययकल्पना न भवति। तदेव एको गोत्रे इति अग्रे नियमः अस्ति। गोत्रे एक एव प्रत्ययः स्यात्। अतः भारद्वाज गोत्रं गोत्रीयः, भारद्वाज गोत्रोत्पन्नः, आङ्गिरस गोत्रोत्पन्नः, गौतम गोत्रोत्पन्नः एवमेव उच्यते। अवरे तत्र मूलपुरुषस्य वंशजाः। अतः तत्र सर्वत्रापि एक एव प्रत्ययः। नो चेत् तत्र सहस्रं जनाः गताः इति कृत्वा सहस्रं प्रत्ययाः स्युः। तेन दीर्घं वाक्यं भवेत्। नाम गुरुचुकायन इत्यस्मात् अण्, पुनः इञ्, पुनः फिन्, एवम् एकस्मात् प्रत्ययान्तात् पुनः प्रत्ययमालां यदि कुर्मः तर्हि एतावत्पर्यन्तं कति जनाः जाताः इत्यपि गणना नास्ति। अतः तस्मिन् कुले उत्पन्नाः इत्यर्थे एकः एव प्रत्ययः। गोत्रे एकः एव प्रत्ययः। गोत्रात् पुनः युवापत्यम् इति एकः प्रत्ययः, तावदेव अभवत्। पुनः तत्र तस्य पुनः गोत्रं, तस्य पुनः पत्यं, तस्य पुनः युवापत्यम् एवं रूपेण प्रत्ययपरम्परा न भवति इति तद्धितप्रकरणे अस्ति। एवञ्च इदानीं ग्लौचुकायनः इति तत्र अण् प्रत्यय, तस्यापत्यमिति अण् प्रत्यये सिद्धम्। ग्लौचुकायनस्य छात्राः इति स्वीकरणीयम्। तस्य छात्राः, तस्य छात्राः इत्यर्थे किं रूपं भवति इति चेत् ततः तदपि ग्लौचुकायनः इत्येव भवति। ग्लौचुकायनस्य छात्रः इत्यर्थेपि ग्लौचुकायनः इति। कथम् इति चेत् ग्लौचुकायनशब्दात् छात्राः इत्यर्थे तस्येदमिति सूत्रेण अण् प्रत्ययो भवति। ग्लौचुकायन अण्। इदानीं ग्लौचुकायन इति यः अण् प्रत्ययः अस्ति स तु युवापत्यम् इत्यर्थे वर्तते। अग्रे यः अण् प्रत्ययः अस्ति स तु छात्राः इत्यर्थे वर्तते। अतः यूनिलुक् इति सूत्रेण अजादौ प्राग्दिव्यतीये विवक्षिते युवप्रत्ययस्य लुक् भवति। युवप्रत्ययस्य लुक् भवति चेत् ग्लौचुकायन ग्लौचुकायन इत्यत्र अकारस्य लोपे पुनः अग्रे अण् अस्ति एव। अतः तत्र आदिवृद्धिः पुनः गच्छति चेदपि पुनः भवत्येव। यतोहि अग्रे तस्येदमिति सूत्रेण छात्रार्थे यः अण् प्रत्ययः तं निमित्तीकृत्य आदिवृद्धिः तिष्ठत्येव। अतः ग्लौचुकायनः इत्येव भवति। युवप्रत्ययस्य लुकि अपि, युवप्रत्ययस्य अणः लुकि अपि तत्र आदिवृद्धिसहितं रूपं तथैव तिष्ठति। अतः ग्लौचुकायनः इत्येव। ग्लुचुकस्य गोत्रापत्यं ग्लुचुकायनिः, ग्लुचुकायनेः अपत्यं ग्लौचुकायनः, ग्लौचुकायनस्य छात्रः ग्लौचुकायनः एव इति।
किमर्थम् इति चेत् तत्र अणः लुकि एतदपि उच्यते। नाम रूपं तु तदेव भवति खलु। तर्हि किमर्थं पुनः अण् प्रत्ययः इति चेत् तत्र अयमपि विशेषः अस्ति। यदा युवप्रत्ययस्य लुक् भवति चेत् पुनः आदिवृद्धिरपि गच्छति। ग्लौचुकायनस्य छात्रः इत्यर्थे तत्र युवा यूनिलुकि सूत्रेण अण् प्रत्ययस्य लुकि यून्यपत्ये यः अण् अस्ति तस्य लुकि आदिवृद्धिरपि गच्छति। तर्हि किं जातं, ग्लुचुकायनि इति जातं। ग्लुचुकायनि पुनः अण् अस्ति एव, अतः पुनः आदिवृद्धिः भवत्येव। तेन पुनः ग्लौचुकायनः इत्येव रूपम्। तदेव उच्यते। नाम ग्लौ ग्लुचुकायनैः अपत्यमपि ग्लौचुकायनः, ग्लौचुकायनस्य छात्रः अपि ग्लौचुकायनः भवति चेत् पुनः किमर्थं तत्र प्रत्ययः इति चेत्, नो चेत् यदि वयम् अत्र लुकं न कुर्मः तर्हि अवश्यं तत्र वृद्धाच्छः इति छप्रत्ययः स्यात्। ग्लौचुकायनस्य छात्राः इत्यर्थे यदि यूनिलुकि सूत्रेण तत्र अण् प्रत्ययस्य युवापत्यार्थकस्य लुकं न कुर्मः तर्हि ग्लौचुकायन इति अस्ति। इदानीं ग्लौचुकायन इति अस्ति। ग्लौचुकायनस्य छात्रः इत्यर्थे ग्लौ इति वृद्धसंज्ञा अस्ति, अतः वृद्धाच्छः इति छप्रत्ययः स्यात्। तर्हि छप्रत्ययः भवति चेत् तत्र ग्लौचुकायनीयः इति स्यात्। किं रूपमिष्टं, ग्लौचुकायनः इत्येव रूपमिष्टम्। अतः किमुक्तम्, अण् प्रत्ययस्य लुक् करणीयः। युवापत्ये विद्यमानस्य अण् प्रत्ययस्य लुक् करणीयः। ये लुक् क्रियते चेत् आदिवृद्धिः गच्छति। आदिवृद्धिः गच्छति चेत् तत्र वृद्धसंज्ञा न भवति। वृद्धसंज्ञा न भवति चेत् वृद्धाच्छः इति छप्रत्ययो न भवति। छप्रत्ययः न भवति चेत् तर्हि सामान्यं यत् सूत्रमस्ति तस्येदमिति, तेन सूत्रेण अण् प्रत्ययो भवति। तर्हि ग्लौचुकायनस्य छात्रः इत्यर्थेपि अण् प्रत्यये तदेव रूपं भवति इति साधितमस्ति। एतावत् मूलमात्रम् अवगतम्। व्याख्यानं तु पुनः तत्र अस्ति। मूलस्य आशयः एवं, ग्लुचुकस्य गोत्रापत्यं ग्लुचुकायनिः इति भिन्न वक्ष्यमाणः भिन्न अग्रे। ततः यून्यण्, ततः युवापत्ये अण् प्रत्ययः। ततः इत्युक्ते ग्लुचुकायनि शब्दात् अण् प्रत्ययः। अण् प्रत्ययः चेत् आदिवृद्धिर्भवति, ग्लौचुकायनः इति सिद्धम्। इदानीं ग्लौचुकायनस्य छात्रः इति तस्मिन् अर्थे किं रूपं भवति इति चेत्, ग्लौचुकायन इत्यस्मात् अण् प्रत्यये पुनः तत्र अण् प्रत्ययस्य नाम युवापत्ये विद्यमानस्य अण् प्रत्ययस्य यूनिलुक् इति लुकि ग्लुचुकायन इति जातम्। ग्लुचुकायन इति चेत् पुनः आदिवृद्धिर्भवति, अतः ग्लौचुकायन ग्लौचुकायनः इति रूपं सिद्धम्। तस्य छात्रोऽपि ग्लौचुकायनः। अणो लुकि वृद्धत्वाभावात् छोन। अणः लुकि नाम अणः इत्युक्ते कस्य अणः, युवापत्यार्थे विद्यमानस्य अण् प्रत्ययस्य लुकि लुक् भवति चेत् अण् प्रत्ययं निमित्तीकृत्य या आदिवृद्धिः सापि गच्छति। तर्हि ग्लुचुकायन इत्येव जातं। ग्लुचुकायन इति चेत् वृद्धत्वं नास्ति, वृद्धसंज्ञा नास्ति चेत् छोऽपि न इति उक्तं, छप्रत्ययोऽपि न भवति इति। अवगतं वा एतावत्? महोदय। इदानीं व्याख्यानं पश्यामः। बालमनोरमायां योनिलुक् प्राग्दीव्यतीयः इत्यनुवृत्तेः प्रत्याधिकाराच्च प्राग्दीव्यतीये प्रत्यये इति लभ्यते। प्राग्दीव्यतीये यथा पूर्वम् उक्तं तथैव प्राग्दीव्यतीयः इति, प्राग्दीव्यतः अण् इति अस्ति, अनुवृत्तिरस्ति, प्रत्ययः परश्च इति अधिकारः अस्ति। अतः प्राग्दीव्यतीये प्रत्यये परे इति लभ्यते। अचीति प्रत्ययविशेषणम्, अतः अजादौ इति तदादिविधिर्भवति। अजादौ प्रत्यये, अजादौ प्राग्दीव्यतीये प्रत्यये इति प्रत्यये इति तत्र विषयसप्तमी वा परसप्तमी वा इति विषयसप्तमी। अतः अजादौ प्राग्दीव्यतीये प्रत्यये विवक्षिते, प्रत्यये चिकीर्षिते, प्रत्ययविषये इति तात्पर्यम्।
तदाह अजादो प्राक्तिवेति ये विवक्षिते इति युवप्रत्ययस्य युवार्थप्रत्ययस्य युवप्रत्ययस्य इत्युक्ते युवार्थकप्रत्ययस्य लुक् भवति इति तात्पर्यम्। एवमेव योनिलुक् इति तत्त्वबोधिन्यां प्राग्दीव्यतीय इति वर्तते, अचि इति च प्रत्ययाधिकाराच्च प्रत्ययः इति लभ्यते। गोत्रे लुगचि इत्यस्मात् तत्र अचि इति अनुवर्तते, प्राग्दीव्यतोन् तत्र प्राग्दीव्यतीयम् इति अनुवर्तते, प्रत्ययाधिकारात् प्रत्ययः इत्यपि अनुवर्तते। तत्सर्वं मेलयित्वा अजादौ प्राग्दीव्यतीये विवक्षिते इति अर्थसिद्धः। प्रत्ययस्य लुकिति संज्ञाकरणात् लब्धः यः प्रत्ययः सः यूनि इति इत्यनेन विशेष्यते। प्रत्ययस्य लुक् इत्युक्ते कस्य प्रत्ययस्य लुक्, कस्मिन् अर्थे विद्यमानस्य प्रत्ययस्य लुक् इति चेत् यूनि इति सप्तम्यन्तमस्ति। अतः युवार्थे युवार्थे यः प्रत्ययः अस्ति तस्य लुक् इति तत्र यः प्रत्ययः इति वर्तते सः यूनि इत्यस्य विशेष्यं भवति। अतः युवार्थकप्रत्ययस्य इत्यर्थसिद्धः। तथा च यूनि यः प्रत्ययः नाम युवापत्यार्थे यः प्रत्ययः तस्य प्रत्ययस्य लुक् भवति इति तात्पर्यम्। तदेव उच्यते युवप्रत्ययस्य इति। साक्षात् युवप्रत्ययस्य इति कथम् इति चेत् युवार्थे विद्यमानस्य प्रत्ययस्य लुक् इति तात्पर्यम्। वक्ष्यमाणः इति। इदानीं बालमनोरमायाम् अग्रे किमस्ति, युवार्थकप्रत्ययस्य इत्यर्थः। युवप्रत्ययस्य नाम युवार्थकप्रत्ययस्य इत्यर्थः। लुकः प्रत्ययादर्शनत्वात् प्रत्ययस्य इति लभ्यते। तत्र प्रत्ययस्य लुक् नाम अजादौ प्राग्दीव्यतीये विवक्षिते इति तत्र उक्तम्। प्रत्यये प्रत्ययस्य इति वारद्वयमस्ति। प्रत्यये परे प्रत्यये विवक्षिते प्रत्ययः परो भवति इत्यनेन तत्र प्रत्ययः इत्यर्थस्तु सिद्ध्यति, प्रत्ययाधिकारात् प्रत्यये इति तु सिद्ध्यति। परन्तु युवप्रत्ययस्य इत्यत्र प्रत्ययस्य इति कथं सिद्ध्यति इत्युक्ते लुक् श्रवणात्। लुक् कस्य भवति, प्रत्ययस्य लुक् श्लोपः, अतः प्रत्ययस्य इति लभ्यते। सः कः प्रत्ययः इत्युक्ते युवार्थे विद्यमानः प्रत्ययः इति तथा सम्बन्धः अत्र उच्यते। अतः लुकः प्रत्ययादर्शनत्वात्, लुक् नाम प्रत्ययादर्शनं, तर्हि प्रत्ययादर्शनं नाम प्रत्ययस्य लुक् इति स्वभावतः सिद्ध्यति। ननु ग्लुचुकस्य गोत्रापत्यं ग्लुचुकायनिः इति कथम्। इदानीं महोदयेन पृष्टं ग्लुचुकस्य गोत्रापत्यं ग्लुचुकायनिः इति कथम्। यतोहि अत इञ् इति इनः प्राप्तेः, अत इञ् इति सूत्रेण इञ् भवति खलु, यतोहि अकारान्तं प्रातिपदिकमस्ति। अतः अत इञ् सूत्रेण गोत्रापत्यार्थेऽपि तत्र इञ् प्रत्यये ऋचुकायनिः इति कथं रूपम् इत्यदाह वक्ष्यमाण इति प्राचामूर्धात् बहुलम् इत्यनेन विशिष्टेन सूत्रेण अत्र ऋचुकशब्दात् इन् प्रत्ययो भवति, इन् प्रत्यये ऋचुकायनि इत्येव भवति। अतः अत्र अत इञ् इति इञ् प्रत्ययो नास्ति इति। इत्यदाह वक्ष्यमाण इति प्राचामूर्धात् इन् बहुलम् इत्यनेन इति शेषः। आयन्नादेशे ग्लुचुकायनिः इति रूपमिति भावः स्पष्टं लिखितम्। फिन् प्रत्ययः भवति चेत् आयन्नादेशो भवति प्रकारस्य। अग्रे फिन् फि इति इकारः अस्ति, अतः आयनिः इति जातम्। आयन् इति आदेशः, अग्रे इकारः आयनिः, अतः ग्लुचुकायनिः इति जातम्। ततः ततः इति, ततः इत्युक्ते ततः यून्यण् इति उक्तं खलु। ततः इत्युक्ते ग्लुचुकायनेः अपत्यार्थे तस्यापत्यम् इत्यणि आदिवृद्धौ यस्येति च इति इकारलोपे ग्लौचुकायनः इति रूपमित्यर्थः। अतः ग्लुचुकायनेः अपत्यमित्यर्थे अण् प्रत्यये ग्लौचुकायनः इति रूपमित्यर्थः। तस्येति, तस्य नाम ग्लौचुकायनस्य छात्रः इत्यर्थे
ग्लौचुकायनस्य छात्रः इत्यर्थे। तस्य इत्युक्ते ग्लौचुकायनस्य छात्रः इत्यर्थे तस्येदमिति अणि, तस्येदमिति सूत्रेण अण् प्रत्यये इदानीं ग्लौचुकायन अण् ग्लौचुकायन अ इति अस्ति। अत्र यः ग्लौचुकायन इति यः आकारः अस्ति सः युवार्थे विद्यमानः अण् प्रत्ययः, तस्यापत्यमिति सूत्रेण अण् प्रत्ययः। तस्य अणः लुक् भवति यूनि लुक् इति सूत्रेण। तस्य लुक् भवति चेत् पुनः ग्लुचुकायन इति जातम्। अग्रे पुनः छात्राः इत्यर्थे अण् प्रत्ययो वर्तते। अतः तस्मिन् अणि परे इदानीं तत्र आदिवृद्धौ ग्लौचुकायनः इत्येव रूपमित्यर्थः, तदेव लिखितम्। ननु युवापत्याणः, युवापत्यमित्यर्थे यः अण् प्रत्ययः अस्ति तस्य यस्येति च इति लोपेनैव इदानीं ग्लौचुकायन अग्रे तस्येदमिति अण्, तर्हि अत्र यस्येति च इति सूत्रेण एव आकारस्य लोपः कर्तुं शक्यते खलु। पुनः यूनिलुक् इति सूत्रेण अण् प्रत्ययस्य किमर्थं लुक् करणीयः इति चेत् यस्येति च इति लोपेनैव छात्रार्थे ग्लौचुकायनः इति रूपसिद्धेः तस्य, तस्य नाम युवापत्यार्थे विद्यमानस्य प्रत्ययस्य अण् प्रत्ययस्य लुग्विधिः अनर्थकः, अनर्थकः, प्रयोजनं नास्ति। नाम यूनिलुक् इति सूत्रेण एव ग्लौचुकायन अ इत्यवस्थायाम् अकारस्य लोपः किमर्थं करणीयः, यस्येति च इति सूत्रेण एव अकारस्य लोपः सिद्ध्यति खलु इति प्रश्नः। प्रश्ने समाधानमस्ति अणोलुकी वृद्धत्वाभावाच्छो न अण् प्रत्ययस्य लुक् यस्येति च इति लोपः भवति चेत् प्रत्ययलोपे प्रत्ययलक्षणं पुनः भवेत् अथवा स्थानविभावः भवेत् किमपि, परन्तु लुक् भवति चेत् तत्र तन्निमित्तम् अङ्गकार्यं न भवति। उता शब्देन लुप्तं तन्निमित्तम् अङ्गकार्यं न, अतः पुनः आदिवृद्ध्यादिकं न तिष्ठति, तत्सर्वं गच्छति, लुकि कृते तत्सर्वं गच्छति। अतः अण् प्रत्ययस्यैव नाम समुदायस्यैव तत्र लुकि अणः लुकि वृद्धत्वाभावात्, नाम अण् प्रत्यये निवृत्ते वृद्धसंज्ञा अपि नाम वृद्धि आदिवृद्धिरपि निवर्तते, तर्हि वृद्धत्वाभावात् छ प्रत्ययो न भवति इति तत्र अण् युवापत्यार्थे अण् प्रत्ययस्य लुकि प्रयोजनमस्ति। लुक् न भवति चेत् पुनः अत्र वृद्धत्वात् छ प्रत्ययः स्यात् इति दोषः। अतः तदेव उच्यते तस् लोपेनैव छात्रार्थे ग्लौचुकायन इति रूपसिद्धेः तस्य युवापत्यार्थे अण् प्रत्ययस्य लुग्विधिः अनर्थकः खलु इति चेत् अणः लुकि अण् प्रत्ययस्य लुकि तत्र आदिवृद्धेः निवृत्तौ वृद्धसंज्ञायाः अप्राप्तौ वृद्धाच्छः इत्यपि न भवति इति तात्पर्यम्। तदेव उच्यते अणोलुकि इत्यस्य आशयः एवमस्ति छात्रार्थक-छप्रवृत्तेः प्रागेव, छात्रार्थे छप्रत्ययात् प्रागेव युवप्रत्ययस्य अणः लुकि, युवप्रत्ययस्य अण् प्रत्ययस्य यूनिलुकि सूत्रेण लुकं कुर्मश्चेत् आदिवृद्धेः निवृत्तौ ग्लुचुकायनि शब्दस्य वृद्धत्वाभावात् ग्लुचुकायनि इति तिष्ठति। तर्हि ग्लुचुकायनि शब्दस्य वृद्धत्वाभावात् छो न भवति, छप्रत्ययो न भवति। युवप्रत्ययस्य लुगभावे तु युवप्रत्ययस्य यदि लुक् न भवति तर्हि ग्लौचुकायन इति भवति। ग्लौचुकायन इति चेत् तत्र वृद्धसंज्ञा भवति, वृद्धत्वात् छ स्यात्, छ प्रत्ययः स्यात्। एतदर्थमेव एतन्निमित्तमेव युवप्रत्ययस्य लुग्विधानमित्यर्थः इति तत्र लिखितम्। स्थितः चातुर्थिकः युवप्रत्यये लुग्, स्थितः चातुर्थिकः, चातुर्थिकः इत्युक्ते तत्र चतुर्थः पुरुषः, तस्य युवप्रत्ययस्य लुक् भवति इति। तत्प्रसङ्गात् द्वैतीयिकः युवप्रत्ययलुगनुक्रम्यते इति। अत्र ग्लुचुकस्य
युवापत्यम् इत्युक्ते चतुर्थापत्यमिति। अतः स्थितः चातुर्थिकः युवप्रत्यये लुक् इति उच्यते। तत्र जीवति तु वंशे युवा इति उक्तम्। तत्र वंशे पूर्वजाः यदि वसन्ति जीवन्ति तदा एव युवसंज्ञा भवति। युवसंज्ञा सर्वदा न भवति। यः तत्र वंशजः जीवति तदा एव तत्र युवसंज्ञा भवति इति अग्रे वयं तस्मिन् विषये पठामः। अद्य एतावदेव पर्याप्तम्। अग्रिमसूत्रम् आरभ्यते। अत्र इदानीं किञ्चित् तत्त्वबोधिन्यां वक्ष्यमाण इति प्राचामवृद्धात् फिन् बहुलमिति वक्ष्यमाणः फिन् इत्यर्थः। अजादौ किं ग्लौचुकायन रूप्यम्। अत्र अजादिप्रत्ययः नास्ति, अतः युवप्रत्ययस्य लुगपि नास्ति। रूप्यप्रत्ययः हलादिप्रत्ययः। प्राग्दिव्यतीये किं ग्लौचुकायनीयं नाम ग्लौचुकायनस्य इदम् इति तत्र ग्लौचुकायनाय इदम् इति ग्लौचुकायनाय हितम् हितम् इत्यर्थे तस्मै हितम् इति सूत्रेण तत्र तस्मै हितम् इत्यर्थे वृद्धाच्छः इति च प्रत्ययः। हितार्थः यः अस्ति सः प्राग्दिव्यतीयः नास्ति, प्राग्दिव्यतीयः अर्थः नास्ति, अतः तत्र तु लुप् नास्ति। तर्हि च प्रत्ययो भवति ग्लौचुकायनीयम् इति रूपम्। इह द्विगोर्लुगनपत्येचि यूनिगोत्रेण इत्येव सूत्रयितुमुचितम् इत्येव सूत्रयितव्यम् इति तत्त्वबोधिनीकारस्य आशयः। नाम द्विगोर्लुगनपत्ये गोत्रे लुगचि यूनि लुक् इति सूत्रत्रयं किमर्थं करोति? द्विगोर्लुगनपत्ये इत्यनेन लुक् भवति अचि परे, पुनः यूनि गोत्रेण तदेव खलु अलुकेव खलु विधीयते। यूनि लुक् इति सूत्रेण युवापत्यार्थे लुक्, पुनः गोत्रे लुगचि इति सूत्रेण अलुक्। अतः तत्र एकेनैव सूत्रेण वक्तुं शक्यते द्विगोर्लुगनपत्ये यूनिगोत्रेण इति एकेनैव सूत्रेण वक्तुं शक्यते खलु इति चेत्, तथा च लुगलुग्रहणं शक्यमकर्तुं। लुक् अलुक् नाम यूनि लुक् इत्यत्र लुग्रहणं त्यक्तुं शक्यं, गोत्रे लुगचि इत्यत्र अलुक् इति ग्रहणं त्यक्तुं शक्यम् इति तत्र प्रौढमनोरमायां चर्चा कृता इत्यर्थः। तत्र फक्तिनोरन्यतरस्यामिति सूत्रे यूनि इत्यस्य मण्डूकप्लुतिः आश्रयणीया। फक्तिनोरन्यतरस्यामिति ततः तत्र पुनः यूनि इत्यस्य मण्डूकप्लुतिः आश्रयणीया इति क्लेशोऽयं लाघवानुरोधेन सोढव्यः। यद्यपि मण्डूकप्लुतिः तत्र स्वीकरणीया भवेत्, तथापि सः क्लेशः लाघवात् नाम सूत्रत्रयापेक्षया एकमेव सूत्रं क्रियते चेत् लाघवं खलु इति तत्र लाघवानुरोधेन सोढव्यः इति कश्चन विचारः। तावदेव। पक्ष्योरन्यतरस्यामिति तत्र अग्रे वर्तते। अग्रे 4191 यो निलुकिति नित्ये लुकि प्राप्ते विकल्पार्थं सूत्रम् इति अग्रे लिखितम्। यो निलुक् इति तत्र 4190 4190 पक्ष्योरन्यतरस्यामिति सूत्रे योनि इत्यस्य मण्डूकप्लुतिः आश्रयणीया। महोदय अष्टाध्यायीक्रमेण तु पूर्वमेव अस्ति। एतत् सूत्रं तु अनन्तरमेव अस्ति किल, यूनि लुक् अनन्तरमेव एतत् अन्यतरस्यां रूपम् अस्ति किल, तर्हि मण्डूकप्लुतिः किमर्थम्? तदेव तदेव योनि लुक् इति नित्ये लुकि प्राप्ते विकल्पार्थं सूत्रम्। कात्यायनस्य छात्रः पूर्वं।
पूर्वसूत्रम् अनुवर्तते इत्यर्थः। फक् भिन्नोर् वा स्यात् इत्यर्थः। न न तत् एवं नास्ति। यदि एकसूत्रं क्रियते एकसूत्रं क्रियते चेत् किं भवति? यदि अ, अ, पक्षिणोरन्यतरस्याम् इति सूत्रे तत्र तत्र इत्युक्ते इदानीं एकसूत्रं क्रियते तर्हि पक्षिणोरन्यतरस्याम् इति सूत्रे अग्रिमसूत्रे यूनि इत्यस्य मण्डूकप्लुतिः आश्रयणीया। हम्म, यूनि गोत्रेण इति अस्ति खलु। तर्हि यूनि इति शब्दस्य अनुवृत्तिः वक्तव्या। यतोहि गोत्रे इति पूर्वमस्ति। पक्विजोरन्यतरस्याम् इति सूत्रे यूनि इत्येव अनुवृत्तिः अपेक्षते, परन्तु तस्मात् पूर्वं किमस्ति? गोत्रे इति अस्ति। अतः गोत्रशब्दम् उत्प्लुत्य यूनिशब्दस्य अनुवृत्तिः स्वीकरणीया भवति एकसूत्रे इति तात्पर्यम्। सः क्लेशः। सम्पूर्णसूत्र अनुवृत्तिः भवेत् इति वा? एकमेव हा? सूत्रं कुर्मः एकमेव हा, सूत्रं कुर्मः हा, चेत् सूत्रस्य सत्यं। एव अनुवृत्तिः भवति। सम्पूर्णसूत्रस्य अनुवृत्तौ तु क्लेशः। अतः यूनि तत्र वस्तुतः पक्विजोरन्यतरस्याम् इति किमर्थम् आरब्धम् इति चेत् यूनिलुक् इति नित्ये प्राप्ते विकल्पार्थम् आरब्धम्। तर्हि तत्र गोत्रे इति अनुवृत्तेः अपेक्षा नास्ति। यदि एकमेव सूत्रं कुर्मश्चेत् पक्विनोः इति सूत्रात् पूर्वं किं पदं भवति? गोत्रे इति पदं भवति। तदेव गोत्रे इति पदम् अननुवर्त्य यूनि इति पदस्य कथम् अनुवृत्तिः शक्यते इत्युक्ते जम्। तत्र गोत्रशब्दम् उत्प्लुत्य अग्रे पक्विनोः इति सूत्रे यूनि इति अनुवर्तते इति तात्पर्यम्। अतः मण्डूकप्लुतिः आश्रयणीया इति कश्चन क्लेशः अस्ति। तथापि एकसूत्रं क्रियते चेत् लाघवं खलु। अतः लाघवानुरोधेन तत्र इत्येव सूत्रयितुम् उचितम् इति तात्पर्यम् तस्य। अवगतं वा? एवं। भिन्नं भिन्नं सूत्रमस्ति चेत् तत्र मण्डूकप्लुते अपेक्षा एव नास्ति। यतोहि पूर्वतनसूत्रमेव यूनिलुक् इति अस्ति, तस्मादेव सर्वम् अनुवर्तते। अतः मण्डूकप्लुतेः प्रश्नः एव नास्ति। एकसूत्रकरणे मण्डूकप्लुतिः नाम तत्र गोत्रे इति शब्दम् अननुवर्त्य यूनिशब्दमेव कथम् अनुवर्तते इति कश्चन विचारः। महोदय, अत्र यूनि इति पदं किमर्थं युवा इति किमर्थं न स्वीकृतं? किमपि सप्तम्यर्थे सप्तमी सप्तमी युवा युवा युवानो युवानः एवं। सप्तम्यां, यतोहि गोत्रे इति सप्तम्यां खलु, तद्वत् यूनि सत्यं। इति यूनः यूनोः यूनां यूनि यूनोः युवसु इति सप्तम्यां सप्तम्यामस्ति। युवन् युवन् शब्दस्य एव सप्तम्याम्। ओके, पुनः अग्रिममङ्गलवासरे मेलिष्यामः। तावत्पर्यन्तं सम्यक् अध्ययनं भवतु। श्वः आचार्य, आरभ्य हा एकः प्रश्नः। हम्म, अत्र आदौ ग्लुचुक इति शब्दात् ग्लुचुकायनिः इति अपत्यार्थे भवति। हम्म, तदनन्तरम् आदौ फिन् प्रत्ययः, तदनन्तरं युवापत्यम् इत्यर्थे अण्, एवं खलु? हम्म, हम्म, ततः छात्रः छात्र इत्यर्थे अण्, हम्म, पुनः अण् प्रत्ययः। हम्म, तत्रापि किं तत्र लुकि आदिवृद्धिः निवर्तते वा? पुनः छात्रार्थे अणिकृते सः आदिवृद्धिः भवति। छात्रार्थ अण् प्रत्ययम् आदाय इति सत्यं स्वीकर्तव्यम्। सत्यं सत्यं सत्यं। लुकि कृते तत्र आदिवृद्धिरपि निवर्तते। आदिवृद्धिः तिष्ठति चेत् पुनः छ प्रत्ययः स्यात्, ऊर्ध्वात् छः। प्रत्ययस्य प्रवृत्तिः स्यात्। अतः लुकि सति तदपि निवर्तते। अण्णस्ति इति कारणेनैव आदिवृद्धिरस्ति।
अण् निवृत्तं चेत् आदिवृद्धिः अपि वर्तते। आदिवृद्धिः हम्म, अस्तु तथा। धन्यवादः। मिलामः। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हि या सर्वविद्या स्वरूपां शारदां प्रणमामि।